श्रीपरमात्मने नमः। अथ द्वितीयोऽध्यायः। श्रीभगवानुवाच अशोच्यानन्यशोचस्तं प्रज्ञावादांश भाषसे तथा सूनगतासुंश्च नानुशोचन्ति पंडितः न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र मुह्यते मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखद आगमापायिनो नित्य तां स्थितिक्षस्व भारत यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ सुमदुःखसुखं दीनं सोमृतत्वाय कल्पते न सतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टवन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि सर्वयेनमिदं ततम् विनाशमव्ययास्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारं यच्चैनं मन्यते हतम् उभौ तौ नाभिजानुतो न हन्यते हन्यमाने शरीरे न जायते म्रियते व कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतो पुरा